भगवते वासुदेवाय। श्रीबादरायणिरुवाच अथैकदात्मजौ प्राप्तौ कृतपादाभिवन्दनौ वसुदेवोऽभिनन्द्याः प्रीत्या सङ्कर्षणाच्युतौ। मुनीनाञ्च वचः श्रुत्वा पुत्रयोर्धामसूचकम् तद्वीर्यैर्जातविश्रम्भः परिभाष्याभ्यभाषत। कृष्ण कृष्ण महायोगिन् सङ्कर्षण सनातन जाने वामस्य यत्साक्षात् प्रधानपुरुषौ परौ। यत्र येन यतो यस्य यस्मै यद्यद्यथा यदा स्यादिदं भगवान् साक्षात् प्रधानपुरुषेश्वरः। एतन्नानाविधं विश्वमात्मसृष्टमधोक्षज आत्मनानुप्रविश्यात्मन् प्राणो जीवो बिभर्ष्यजः। प्राणादीनां विश्वसृजां शक्तयो याः परस्यताः पारतन्त्र्याद्वै सादृश्याद्वयोश्चेष्टैव चेष्टता। कान्तिस्तेजः प्रभा सत्ता चन्द्राग्न्यर्कर्क्षविद्युता यत्स्थैर्यं भूभृतां भूमेर्वृत्तिर्गन्धोऽर्थतो भवान्। तर्पणं प्राणनमपां देवत्वं ताश्च तद्रसः ओजस्सहो बलं चेष्टा गतिर्वायोस्तवेश्वर। दिशां त्वमवकाशोऽसि दिशःखं स्फोट आश्रयः। नादो वर्णस्त्वमोङ्कार आकृतीनां पृथक्कृतिः इन्द्रियं त्विन्द्रियाणां त्वं देवाश्च तदनुग्रहः। अवबोधो भवान् बुद्धेर्जीवस्यानुस्मृतिः सति भूतानामसि भूतादिरिन्द्रियाणां च तैजसः। वैकारिको विकल्पानां प्रधानमनुशायिनां नश्वरेष्विह भावेषु तदसि त्वमनश्वरम्। यथा द्रव्यविकारेषु द्रव्यमात्रं निरूपितम् सत्त्वं रजस्तमजिति गुणास्तद्वृत्तयश्च याः त्वय्यद्धा ब्रह्मणि परे कल्पिता योगमायया। तस्मान्न सन्त्यमी भावा यर्हि त्वयि विकल्पिताः। त्वञ्चामीषु विकारेषु ह्यन्यदाव्यावहारिकः गुणप्रवाहये तस्मिन्न बुधास्त्वखिलात्मनः। गतिं सूक्ष्मामबोधेन संसरन्तीह कर्मभिः यदृच्छया नृतां प्राप्य सुकल्पामिह दुर्लभां। स्वार्थे प्रमत्तस्य वयो गतं त्वन्माययेश्वर। असावहं ममैवैते देहे चास्यान्वयादिषु स्नेहपाशैर्निबध्नाति भवान् सर्वमिदं जगत्। युवान्ननः सुतौ साक्षात् प्रधानपुरुषेश्वरौ भूभारक्षत्रक्षपण अवतीर्णौ तथार्थः। तत्ते गतोऽस्म्यर्णमद्य पदारविन्दमापन्न संसृतिभयापहमार्तबन्धो। एतावतालमलमिन्द्रियलालसेन मर्त्यात्मदृक्त्वयि परे यदपत्यबुद्धिः। सूतीगृहेण नु जगाद भवानजोनौ सञ्जज्ञयित्यनुयुगन् निजधर्मगुप्त्यै। नानातनोर्गगनवद्विदधज्जहासि को वेद भूम्न उरुगाय विभूतिमायाम्। श्रीशुक उवाच आकर्ण्येत्थं पितुर्वाक्यं भगवान् सात्वतर्षभः प्रत्याह प्रश्रयानम्रः प्रहसञ्छलक्ष्णया गिरा। श्रीभगवानुवाच वचो वः समवेतार्थं तातैतदुपमन्महे। यन्नः पुत्रान् समुद्दिश्य तत्त्वग्राम उदाहृतः अयं यूयमसावार्य इमे च द्वारकौकसः। सर्वेऽप्येवं यदुश्रेष्ठविमृश्याः सचराचरम्। आत्मा ह्येकः स्वयं ज्योतिर्नित्योऽन्यो निर्गुणो गुणैः। आत्मसृष्टैस्तत्कृतेषु भूतेषु बहुधेयते। खं वायुर्ज्योतिरापो भूस्तत्कृतेषु यथाशयम्। आविस्तिरोऽल्पभूर्येको नानात्वं यात्यसावपि। श्रीशुक उवाच एवं भगवता राजन् वसुदेव उदाहृतम् श्रुत्वा विनष्टनानाधीस्तूष्णीं प्रीतमना अभूत्।
अथ तत्र कुरुश्रेष्ठ देवकी सर्वदेवता श्रुत्वा नीतं गुरोः पुत्रमात्मजाभ्यां सुविस्मिता कृष्णरामौ समाश्राव्य पुत्रान् कंसविहिंसितान् स्मरन्ती कृपणं प्राह वैक्लव्यादश्रुलोचना देवक्युवाच राम रामाप्रमेयात्मन् कृष्णयोगेश्वरेश्वर वेदाहं वां विश्वसृजामीश्वरावादिपूरुषौ कालविध्वस्तसत्त्वानां राज्ञामुच्छास्त्रवर्तिनां भूमेर्भारायमाणानामवतीर्णौ किलाद्य मे यस्यां शांशांशभागेन विश्वोत्पत्तिलयोदयाः भवन्ति किल विश्वात्मं स्तन्त्वाद्याहं गतिं गता चिरान्मृतसुता दाने गुरुणा कालचोदितौ आनिन्यथुः पितृस्थानाद् गुरवे गुरुदक्षिणाम् तथा मे कुरुतं कामं युवां योगेश्वरेश्वरौ भोजराजहतान् पुत्रान् कामये द्रष्टुमाहृतान् ऋषिरुवाच एवं संचोदितो मात्रा रामः कृष्णश्च भारत सुतलं संविविशतुर्योगमायामुपाश्रितौ तस्मिन् प्रविष्टावुपलभ्य दैत्यराड्विश्वात्मदैवं सुतरान् तथात्मनः तद्दर्शनाह्लादपरिप्लुताशयः सद्यः समुत्थाय ननामसान्वयः तयोः समानीय वरासनं मुदा निविष्टयोस्तत्र महात्मनोस्तयोः दधारपादाभवनिज्य तज्जलं सवृन्द आब्रह्म पुनद्यदम्बुः समर्हयामास सतो विभूतिभिर्महार्हवस्त्राभरणानुलेपनैः ताम्बूलदीपामृतभक्षणादिभिः स्वगोत्रवित्तात्मसमर्पणेन च स इन्द्रसेनो भगवत्पदाम्बुजं बिभ्रन्मुहुः प्रेम विभिन्नया उवाच हानन्दजलाकुले क्षणः प्रहृष्टरोमा नृपगद्गदाक्षरम् बलिरुवाच नमोऽनन्ताय बृहते नमः कृष्णाय वेधसे साङ्ख्ययोगवितानाय ब्रह्मणे परमात्मने दर्शनं वां हि भूतानां दुष्प्रापं चाप्यदुर्लभम् रजस्तमस्वभावानां यन्नः प्राप्तौ यदृच्छया दैत्यदानवगन्धर्वाः सिद्धविद्याध्रचारणाः यक्षरक्षः पिशाचाश्च भूतप्रमथनायकाः विशुद्धसत्त्वधाम्न्यद्धा त्वयि शास्त्रशरीरिणे नित्यं निबद्धवैरास्ते वयञ्चान्ये च तादृशाः केचनोद्बद्धवैरेण भक्त्या केचन कामतः न तथा सत्त्वसंरब्धाः सन्निकृष्टाः सुरादयः इदमित्थमिति प्रायस्तव योगेश्वरेश्वर न विदन्त्यपि योगेशा योगमायां कुतो वयम् तन्नः प्रसीद निरपेक्ष विमृग्ययुष्मत्पादारविन्दधिषणान्यगृहान्धकूपात् निष्क्रम्य विश्वशरणाङ्घ्रिपलब्धवृत्तिः शान्तो यथैक उत सर्वसखैश्च रामे साध्यस्मानीशितव्येष निष्पापान् कुरु नः प्रभो पुमान् यच्छ्रद्धयातिष्ठंश्चोदनाया विमुच्यते श्रीभगवानुवाच आसन्मरीचेः षट्पुत्रा ऊर्णायां प्रथमेऽन्तरे देवाः कञ्जहसुर्वीक्ष्य सुतान्यभितुमुद्यतम् तेनासुरे मगन्योनिमधुना वद्यकर्मणा हिरण्यकशिपोर्जातानीतास्ते योगमायया देवक्या उदरे जाता राजन् कंसविहिंसिताः साताञ्छोचत्यात्मजान् स्वांस्त इमे ध्यासतेऽन्तिके इत एतान् प्रणेष्यामो मातृशोकापनुत्तये ततः शापाद्विनिर्मुक्ता लोकं यास्यन्ति विज्वराः स्मरोद्गीतः परिष्वङ्गः पतङ्गः क्षुद्रभृद्घृणी षडिमे मत्प्रसादेन पुनर्यास्यन्ति सद्गतिम्
इत्युक्त्वा तान् समादाय इन्द्रसेनेन पूजितौ पुनर्द्वारवतीमेत्य मातुः पुत्रानयच्छता तान् दृष्ट्वा बालकान् देवी पुत्रस्नेहस्नुतस्तनी परिष्वज्याङ्कमारोप्य मूर्ध्न्यजिघ्रदभीक्ष्णशः अपाययत्स्तनं प्रीता सुतस्पर्शपरिप्लुता मोहिता मायया विष्णोर्यया सृष्टिः प्रवर्तते पीत्वामृतं पयस्तस्याः पीतशेषं गदाभृतः नारायणाङ्गसंस्पर्शप्रतिलब्धात्मदर्शनाः ते नमस्कृत्य गोविन्दं देवकीं पितरं बलम् मिषतां सर्वभूतानां ययुर्धामधिवौकसा तं दृष्ट्वा देवकी देवी मृतागमननिर्गमम् मेने सुविस्मिता मायां कृष्णस्य रजितान् नृप एवं विधान्यद्भुतानि कृष्णस्य परमात्मनः वीर्याण्यनन्तवीर्यस्य सन्त्यनन्तानि भारत सूत उवाच य इदमनुशृणोति श्रावयेद्वा मुरारेश्चरितममृतकीर्तेर्वर्णितं व्यासपुत्रैः जगदघभिदलं तद्भक्तसत्कर्णपूरं भगवति कृतचित्तो याति तत्क्षेमधाम इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे उत्तरार्धे मृताग्रजानयनं नाम 85तमोऽध्यायः। सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द।